कोविड-19 महामार्याः विरुद्धं सूच्यौषधप्रयोगाभियानं सजवं प्रचलति। इदानीं यावत् 70 कोटितः अपि अधिकजनाः सूच्यौषधं प्राप्तवन्तः। केन्द्रीय स्वास्थ्य मंत्री मनसुख मांडवीय एताम् उपलब्धिम् अभिलक्ष्य स्वास्थ्यकर्मिभ्यः शुभकामनाः प्रदत्तवान्। वियना नगरे संसदः अध्यक्षाणां पंचमं विश्वसम्मेलनं कोविड-19 महामारीतः उत्पन्नानां समाह्वानानां सम्मुखीकरणाय विश्वस्तरे कृतानां कार्याचरणानां विषये चर्चा। लोकसभा अध्यक्षः ओम बिरला महामार्याः अनन्तरं वैश्विक अर्थव्यवस्थायाः पुनरुत्थानाय च सदस्यदेशानां मध्ये समन्वय सहयोग समेधने बलं प्रदत्तवान्। उपराष्ट्रपतिः एम वेंकैया नायडुः उक्तवान् यत् नेत्रदानं प्रति जनजागरणस्य आवश्यकता अस्ति। उक्तं च यत् देशे यावत् प्रमाणेन कॉर्निया इत्येतस्याः आवश्यकता अस्ति तावत् न प्राप्नोति। भारत जापानयोर्मध्ये पर्यावरणस्य प्रकरणे प्रथमा उच्चस्तरीया नीतिवार्ता सम्पन्ना। सम्मेलने द्वयोः देशयोः पर्यावरणमन्त्रिणौ भागं गृहीतवन्तौ। उपवेशने वायुप्रदूषणं समेत्य जलवायुपरिवर्तनसन्निभेषु प्रकरणेषु चर्चा। तालिबानेन अन्तरिम प्रशासनस्य औपचारिकी घोषणा कृता। काबुले अधिग्रहणस्य 12 दिनानन्तरम् अफगानिस्ताने नूतन प्रशासनस्य संघटनाय घोषणा। मुल्ला मोहम्मद हसन आखुन्दः प्रधानमन्त्री भविष्यति। प्रतिरोधी नेतारः तालिबान प्रशासनस्य संघटनम् अवैधम् उक्तवन्तः। कनाडायाः लेला एनी फर्नाण्डिस् वर्षस्य चतुर्थे ग्रैंड स्लैम यूएस ओपन स्पर्धायाः उपान्त्यचक्रं प्रविष्टवती। प्रागुपान्त्यचक्रे यूक्रेनस्य एलिना स्वितोलिनां पराजितवती। अपरत्र पुरुषैकलवर्गे रूस देशस्य डेनियल मेदवेदेवः अनारतं तृतीयवारं यूएस मुक्त स्पर्धायाः उपान्त्यचक्रं प्रविष्टवान्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतं डीडी न्यूज़ वार्ता प्रसारणे एतस्मिन्। अथ वार्ताः विस्तरेण। महामार्याः निराकरणाय देशे राष्ट्रव्यापी कोरोना सूच्यौषधप्रयोगाभियानं प्रचलत् अस्ति। तावत् देशेन अस्मिन् सूच्यौषधप्रयोगाभियाने महत्वपूर्णा उपलब्धिः प्राप्ता। स्वास्थ्य मंत्री मनसुख मांडवीय उक्तवान् यत् देशे साम्प्रतं यावत् भूयोऽपि 70 कोटि जनेभ्यः सूच्यौषधं प्रदत्तम्। एतेषु 10 कोटितः अपि अधिकानि सूच्यौषधानि गतेषु 13 दिनेषु एव वितरितानि। श्री मांडवीय इमां महत्वपूर्णम् उपलब्धिम् अवलम्ब्य स्वास्थ्यकर्मीजनान् वर्धापितवान्। अत्रान्तरे देशे महामारीतः स्वस्थता प्रतिशतता वर्धित्वा 97.48 सञ्जाता। प्रधानमन्त्री नरेन्द्र मोदी गतदिने उक्तवान् आसीत् यत् भारते प्रतिदिनं 25 लक्षाधिक 1 कोटि जनाः कोरोना सूच्यौषधं प्राप्नुवन्तः सन्ति। इयं संख्या कतिपय देशानां जनसंख्यातः अपि अधिका अस्ति। लोकसभायाः अध्यक्षः ओम बिरलाः वियनायां संसदः अध्यक्षाणां पंचमे विश्वसम्मेलने भागं गृहीतवान्। कोरोना महामारीतः उत्पन्नानां समाह्वानानां सम्मुखीकरणाय विश्वस्तरे कृतानां कार्याणाम् अथ जनतायाः सहायतायां बहुपक्षवादी कार्यनीतेः सफलता इति विषये सम्मेलनम् इदम् आयोजितम् आसीत्। महामार्याः काले भारतद्वारा कृतानां कार्याणाम् उल्लेखं कुर्वन् ओम बिरला उक्तवान् यत् महामार्याः समये भारतेन मानवतायाः रक्षायै शीघ्रं सहायतां प्रापयितुम् अग्रणी भूमिका निर्व्यूढा। तेन कथितं यत् वयं वैश्विक स्वास्थ्यं कल्याणं च प्रति स्वीय प्रतिबद्धतायाः अनुरूपं भूयोऽपि 150 देशेभ्यः सूच्यौषधम् औषधानि अन्येषां चापि उपकरणानाम् आपूर्तिं कृतवन्तः। उपराष्ट्रपतिः एम वेंकैया नायडुः उक्तवान् यत् नेत्रदानं प्रति जनजागरणस्य आवश्यकता अस्ति। तेनोक्तं यत् देशे यावत् प्रमाणेन कॉर्निया इत्येतस्याः आवश्यकता अस्ति तावत् न प्राप्नोति।
उपराष्ट्रपतिः अवदत् यत् नेत्राणाम् अवधानतायै ग्रामीणक्षेत्रेषु नेत्रचिकित्सालयानाम् उद्घाटनस्य आवश्यकता अस्ति। सः एम्स चिकित्सालये आयोजिते 37तमे राष्ट्रीय नेत्रदान कार्यक्रमं सम्बोधयति स्म। तेन उपराष्ट्रपतिना उक्तं यत् बालाः दूरदर्शनचलभाषादि वस्तुभ्यः दूरतां पालयन्तु येन ते एतेषां हानिप्रदवस्तूनां स्वभावं न पालयन्तु। People should be made aware that the noble act of donating their eyes would enable people with corneal blindness to see the beautiful world by restoring their vision. If all of us make pledge to donate our eyes, we can treat the entire backlog of cases waiting for corneal transplant. भारत जापानयोर्मध्ये पर्यावरणस्य प्रकरणे प्रथमा उच्चस्तरीया नीतिवार्ता सम्पन्ना। सम्मेलने द्वयोः देशयोः पर्यावरणमन्त्रिणौ भागं गृहीतवन्तौ। अत्र उपवेशने वायुप्रदूषणं समेत्य सतत प्रौद्योगिकी परिवहन जलवायु परिवर्तन समुद्रे अवकर फ्लोरोकार्बन अथ COP26 सन्निभेषु प्रकरणेषु चर्चा जाता। द्वौ अपि देशौ प्राकृतिक संसाधनानाम् अधिकतम उपयोगे अल्प कार्बन उत्सर्जने अपि च हरित हाइड्रोजन समानेषु क्षेत्रेषु मिलित्वा कार्याचरणार्थं दृढानां संभावनानाम् अन्वेषणाय सहमतिं प्रकटितवन्तौ। भारतेन पर्यावरणे भारत जापानयोः द्विपक्षीय सहयोगस्य महत्त्वं स्वीकृतम्। भारते च नव प्रौद्योगिकीनां घोषणाम् अवलम्ब्य जापान द्वारा कृताः प्रयासाः प्रशंसिताः। सममेव देशौ पर्यावरणे द्विपक्षीय सहयोगम् अतोपि सुदृढं कर्तुं JCM इति विषयिणीं चर्चां वर्धयितुं सहमतिं प्रकटितवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी गतदिने शिक्षकपर्वणः प्राक् सम्मेलनं सम्बोधितवान्। सः न केवलं छात्राणां भविष्यं प्रति शिक्षकाणां योगदानं प्रशंसितवान्, प्रत्युत शिक्षाक्षेत्रसम्बद्धानाम् अनेकासां महत्त्वपूर्णानां योजनानां शुभारम्भम् अपि कृतवान्। कठिने समये देशस्य छात्राणां भविष्यं प्रति शिक्षकाणां योगदानस्य प्रशंसां कुर्वन् प्रधानमन्त्री उक्तवान् यत् यदि वयं परिवर्तनस्य काले स्मः तर्हि सौभाग्यवशात् अस्माकं समक्षम् आधुनिक अथ भविष्यस्य आवश्यकतायाः अनुरूपं नवा राष्ट्रिय शिक्षानीतिः अपि अस्ति। श्रीमोदी एतां शिक्षानीतिम् उन्नेतुं समाजस्य सहभागितायाः आग्रहं कृतवान्। NEP के फॉर्मुलेशन से लेकर इम्प्लीमेंटेशन तक हर स्तर पर एकेडमिशियंस का, एक्सपर्ट्स का, टीचर्स का, सबका योगदान रहा है। आप सभी इसके लिए प्रशंसा के पात्र हैं। अब हमें इस भागीदारी को एक नए स्तर तक लेकर जाना है। हमें इसमें समाज को भी जोड़ना है। अत्रावसरे प्रधानमन्त्रिणा यासां योजनानां शुभारम्भं कृतवान् तासु भारतीय सांकेतिक भाषा शब्दकोशः, भाषमाणानि पुस्तकानि, CBSE विद्यालयस्य गुणवत्ता आश्वासन अथ आकलन रूपरेखा, निपुण भारताय निष्ठा शिक्षक प्रशिक्षण कार्यक्रमः अपि च विद्यांजलि पोर्टल इत्यादीनि सम्मिलितानि सन्ति। प्रधानमन्त्री उक्तवान् यत् एताः योजनाः भविष्यकाले भारताय आकारप्रदाने महत्त्वपूर्णां भूमिकां निभालयिष्यन्ति। युगपद एव तेन शिक्षायाः क्षेत्रे जनानां सहभागितायां बलं प्रदत्तम्। विद्यांजलि 2.0 इसी पुरातन परंपरा को अब एक नए कलेवर में मजबूत करेगी। देश ने सबका साथ, सबका विकास, सबका विश्वास के साथ सबका प्रयास का जो संकल्प लिया है, विद्यांजलि 2.0 उसके लिए
एक बहुत ही जीवंत प्लेटफॉर्म की तरह है, वाइब्रेंट प्लेटफॉर्म की तरह है। इसमें हमारे समाज को, हमारे प्राइवेट सेक्टर को आगे आना है और सरकारी स्कूलों में शिक्षा की गुणवत्ता बढ़ाने में अपना योगदान देना है। पर्वणः काले यात्रिणां सुविधां ध्यात्वा अतिरिक्तं जनसम्मर्दं च अल्पं कर्तुं भारतीय रेल विभागेन विभिन्न गन्तव्यानां कृते 61+200 गणपति स्पेशल इति विशिष्टानि रेलयानानि सञ्चालयति। रेलमन्त्रालयः उक्तवान् यत् मध्य रेलभागः 1+200, पश्चिम रेलभागः 240 च रेलयानानि चालयति। तत्रैव कोंकण रेलवे कॉर्पोरेशन लिमिटेड इति 18 गणपति स्पेशल इत्याख्यानां रेलयानानि सञ्चालयिष्यति। बिहारे जलौघ प्रभावितेषु क्षेत्रेषु परिष्कारः दृश्यते। कोसी गण्डक नदीभ्यां जलप्रवाहः अल्पप्रायः जातः। तत्रैव मुंगेरे गंगायाः जलस्तरे न्यूनता आगता अस्ति। जलौघ कारणेन दीर्घकालात् पिनद्ये दरभंगा समस्तीपुर रेलखण्डे रेलसेवा अपि पुनः आरब्धा। जलौघ पीडितानां सहायतार्थं साहाय्य शिविराणि स्थापितानि सन्ति। सामुदायिक भोजनशालानां सुविधा अपि प्रदत्ता अस्ति। जलौघेन दुष्प्रभावितेषु स्थलेषु राष्ट्रियापत् प्रतिकार बलं सहायता कार्यं सजवं प्रचालयति। असमे जलपूर स्थितौ अनुक्रमं परिष्कारः भवति। राज्ये जलौघ प्रभावितानां जनपदानां संख्यायाम् अपि अल्पता दृष्टा। असमे राज्य आपदा प्रबंधन प्राधिकरणस्य अनुसारं राज्यस्य 11 जनपदेषु जलौघ दुष्प्रभावितानां जनानां संख्या प्रायः 20,000 अस्ति। राज्ये स्थापितेषु शिविरेषु आश्रयं प्राप्तवतां जनानां संख्यायाम् अपि अपचितिः दृश्यते। तालिबानेन अंतरिम प्रशासनस्य औपचारिकी घोषणा कृता। काबुले अधिग्रहणस्य 12 दिनानन्तरम् अफगानिस्ताने नूतन प्रशासनस्य संघटनाय घोषणा जाता। सूचनानुसारं मुल्ला मुहम्मद हसन आखुन्दः प्रधानमन्त्री भविष्यति। सिराजुद्दीन हक्कानी गृहमन्त्री अथ रक्षामन्त्री मुल्ला याकूबः भविष्यन्ति। मौलवी अमीर खान मुत्तकीः विदेशमन्त्री रूपेण शपथं ग्रहीष्यति। थलसेनायाः प्रमुखः स्टाफ कारी फसुद्दीनः भविष्यति। अफगानिस्तानस्य प्रतिरोधी नेतारः तालिबान प्रशासनस्य संघटनम् अवैधम् उक्तवन्तः। तत्रैव आशा वर्धिता यत् अफगानिस्ताने पुनरेकवारं व्यापार सम्बद्धं कार्याचरणं सुचारुतया भविष्यति। जनजीवनं च सामान्यं भविष्यति। कनाडायाः लेला एनी फर्नांडिस इत्येषा वर्षस्य चतुर्थी ग्रैंड स्लैम यूएस ओपन स्पर्धायाः उपान्त्यचक्रं प्रविष्टवती। प्रागुपान्त्यचक्रे लेहलाः यूक्रेनस्य एलिना स्वितोलिनां पराजितवती। तत्रैव एकस्मिन् अन्ये महिला प्रागुपान्त्यचक्रे बेलारूसस्य आर्यन सबालेंका विजितवती। उपान्त्यचक्रं च प्रविष्टवती सबालेंका अस्यां स्पर्धायां चेक रिपब्लिक देशस्य बारबोरा क्रेजिसिकोवां पराभूतवती। अपरत्र पुरुषैकल वर्गे रूस देशस्य डेनियल मेदवेदेवः अनारतं तृतीयवारं यूएस मुक्त स्पर्धायाः उपान्त्यचक्रं प्रविष्टवान्। प्रागुपान्त्यचक्रे मेदवेदेवः डच क्रीडकं बॉटिक वैन डे जेर्शल्फं पराभवत्। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।